सर्वत्र देवी नाम संकीर्तनं श्रीमहादेव्यै नमः। ॐ श्रीगुरुभ्यो नमः। देवीनारायणीयं दशकं 7 शुकोत्पत्ति। कृष्णस्य तस्यारणितः शुकाख्यस्तव प्रसादादजनिष्टपुत्रः हृष्टो मुनिर्मङ्गलकर्म चक्रे तत्राविधेया ववृषुः सुमानि केचिज्जगुः केचन वाद्यघोषं चक्रुश्च नागेन नृदुः स्त्रियश्च वायुर्ववौ स्पर्शसुखः सुगन्धः शुकोद्भवे सर्वजनाः प्रहृष्टाः बालः ससद्यो ववृधे सुचेता बृहस्पतेराप्तसमस्तविद्यः दत्त्वा विनीतो गुरुदक्षिणां च प्रत्यागतो हर्षयति स्म तातम् युवानमेकान्ततपःप्रवृत्तं व्यासः कदाचित् शुकमेव मूचे वेदांश्च शास्त्राणि च वेत्सि पुत्र कृत्वा विवाहं भव सद्गृहस्थः सर्वाश्रमाणां कवयो विशिष्टा गृहाश्रमं श्रेष्ठतरं वदन्ति तमाश्रितस्तिष्ठति लोकयेष यजस्व देवान् विधिवत् पितृंश्च तवास्तु सत्पुत्रऋणादहं च मुच्येय मां त्वं सुखिनं कुरुष्व पुत्रः सुखायात्र परत्र च स्यात् त्वां पुत्रतीव्रैरलभे तपोभिः किञ्च प्रमादीनि सदेन्द्रियाणि हरन्ति चित्तं प्रसभं नरस्य पश्यन् पिता मे जननीं तपस्वी पराशरोऽपि स्मरमोहितोऽभूत् य आश्रमादाश्रममेति तत्तत्कर्माणि कुर्वन् स सुखी सदा स्यात् गृहाश्रमो नैव च बन्धहेतुस्त्वया च धीमन् क्रियतां विवाह एवं ब्रुवाणोऽपि शुकं विवाहाद्यसक्तमाज्ञाय पितेव रागी पुराणकर्ता च जगद्गुरुः स मायानिमग्नोऽश्रुविलोचनोऽभूत् भोगेषु मे निःस्पृहतास्तु मातः प्रलोभितो मा करवाणि पापं मा बाधतां मातव देवि माया मायाधिनाधे सततं नमस्ते मायाधिनाधे सततं नमस्ते मायाधिनाधे सततं नमस्ते। सर्वत्र देवी नाम संकीर्तनं श्रीमहादेव्यै नमः। ॐ श्रीगुरुभ्यो नमः।